ओम अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थ सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ओम नमः चण्डिकायै। ओम विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्धधारिणे। सर्वमेतद् विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं चाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवन्ता देवी स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकं। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर। कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं। स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः। समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां। सोऽपि क्षेमं वाप्नोति सर्वमेवं न संशयः। कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः। ददाति प्रतिगृह्णाति नान्यथेषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितं। यो निष्किलां विधायैनां नित्यं जपति संस्फुटं। स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः। न चैवाप्यर्थस्तस्य भयं क्वापीह जायते। नापमृत्युवशं याति मृतो मोक्षं वाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वित न कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्न मिदं प्रारभ्यते बुधे। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन चाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यते। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षः स्तूयते सा न किं जने। ओम इति देव्या कीलकस्तोत्रं सम्पूर्णम्।